अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपाः परशुरामश्च सप्तैते चिरञ्जीविनः सप्तैतान् संस्मरे नित्यं मार्कण्डेयमथाष्टमम् जीवेद्वर्षशतं सोऽपि सर्वव्याधिविवर्जितः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपाः परशुरामश्च सप्तैते चिरञ्जीविनः सप्तैतान् संस्मरे नित्यं मार्कण्डेयमथाष्टमम् जीवेद्वर्षशतं सोऽपि सर्वव्याधिविवर्जितः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपाः परशुरामश्च सप्तैते चिरञ्जीविनः सप्तैतान् संस्मरे नित्यं मार्कण्डेयमथाष्टमम् जीवेद्वर्षशतं सोऽपि सर्वव्याधिविवर्जितः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपाः परशुरामश्च सप्तैते चिरञ्जीविनः सप्तैतान् संस्मरे नित्यं मार्कण्डेयमथाष्टमम् जीवेद्वर्षशतं सोऽपि सर्वव्याधिविवर्जितः।